अथ पञ्चदशोऽध्यायः। सूत उवाच एवं कृष्णसखः कृष्णो भ्रात्रा राज्ञा विकल्पितः नानाशङ्कास्पदं रूपं कृष्णविश्लेषकर्षितः शोकेन शुष्यद्वदन हृत्सरोजो हतप्रभः विभुं तमेवानुध्यायन् नाशक्नोत् प्रतिभाषितुं कृच्छ्रेण संस्तभ्य शुचः पाणिनां मृज्जनेत्रयोः परोक्षेण समुन्नद्ध प्रणयोत्कण्ठ्यकातरः सख्यं मैत्रीं सौहृदं च सारथ्यादिषु संस्मरन् नृपमग्रजमित्याह बाष्पगदया गिरा। अर्जुन उवाच वञ्चितोऽहं महाराज हरिणा बन्धुरूपिणा येन मे परितं तेजो देवविस्मापनं महत् यस्य क्षणवियोगेन लोको यः प्रियदर्शनः थेन रहितो ह्येष मृतकः प्रोच्यते यथा यत्संश्रयाद् द्रुपदगेहमुपागतानां राज्ञां स्वयं वरमुखे स्मरदुर्मदानां तेजोरितं खलु मया भियतश्च मत्स्यः सज्जीकृतेन धनुषा धिगता च कृष्णा यत्सन्निधावहमुखाण्डवमग्नयेतामिन्द्रं च सामरगणं तमसा विजित्य लब्धा सभामयकृताद् भूतशिल्पमाया दिग्भ्यो हरन् नृपतयो बलिमाध्वरेते यत्तेजसा नृपशिरोऽङ्घ्रिमहन्मखार्थे आर्योऽनुजस्तव गजा युतसत्त्ववीर्यः तेनारिताः प्रमथनाथ मखाय भूपा यन्मोचितास्तदनयन् बलिमाध्वरेते पत्न्यास्तवाधिमखदृप्तमहाभिषेकश्लाघिष्टचारुकवरं कितवैः सभायां सृष्टं विकीर्य पदयोः पतिताश्रुमुख्या यैस्तत्स्त्रियो कृतहते शविमुक्तकेशाः यो नो जुगोपवनमेत्य दुरन्तकृच्छ्राद् दुर्वाससो रिविहितादयुताग्रभोग्यः शाकान्नशिष्टमुपयोज्य यतस्त्रिलोकीं तृप्ता ममस्तसलिले विनिमाग्नसङ्गः यत्तेजसाथ भगवान् युधिशूलपाणिर्विस्मापितः स गिरिजो श्रमदान्निजं मे अन्येऽपि चाहममुनैव कलेवरेण प्राप्तो महेन्द्रभवने महदासनार्धम् तत्रैव मे विहरतो भुजदण्डयुग्मं गाण्डीवलक्षणमरातिवधाय देवाः सेन्द्राः श्रिता यदनुभावितमाजमीढ तेनाहमध्यमुषितः पुरुषेण भुम्ना यद्बान्धवः कुरुबलाब्धिमनन्तपारम् एको रथेन ततरे हमतार्यसत्त्वं प्रत्यारितं बहुधनं च मया परेषां तेजास्पदं मणिमयं चरितं शिरोभ्यः यो भीष्मकर्णगुरुशल्य च मूष्वदभ्र राजन्यवर्यरथमण्डलमण्डितासु अग्रेचरो मम विभो रथयूथपानाम् आयुर्मनांसि च दृशा सह ओज आर्च्छत् यद्दोषुमा प्रणिहितं गुरुभीष्मकर्ण नप्तृत्रिगर्तशरशैन्धवबालिकाद्यैः अस्त्राण्यमोघमहिमानि निरूपितानि नोपस्पृशुर्नृहरिदासमिवासुराणि सौत्ये वृतः कुतुमिनात्मद ईश्वरो मे यत्पादपद्ममभवाय भजन्ति भव्याः मां श्रान्तवाहमरयो रथिनो भुविष्ठं न प्राहरन् यदनुभाव निरस्तचित्ताः नर्माण्युदाररुचिरस्मितशोभितानि हे पार्थ हेऽर्जुन सखे कुरुनन्दनेति सञ्जल्पितानि नरदेव हृदिस्पृशानि स्मर्तुर्लुठन्ति मम माधवस्य सय्यासनाटनविकत्थनभोजनादि श्वैक्याद्वयः सरितवानिति विप्रलब्धः सख्युः सखेव पितृवत्तनयस्य सर्वं सेहे महान्महितया पुमतेरघं मे सोऽहं नृपेन्द्ररहितः पुरुषोत्तमेन सख्या प्रियेण सुहृदा हृदयेन शून्यः
अध्वन्युरुक्रमपरिग्रहमङ्गरक्षन् गोपैरसद्भिरबलेव विनिर्जितोऽस्मि। तद्वै धनुस्त इषवः सरथो हयास्ते सोऽहं रथे नृपतयो यत आनमन्ति। सर्वं क्षणेन तदभूसद ईशरिक्तं भस्मन् हुतं कुहकराद्धमिवोक्तमूष्यां। राजस्त्वयाभिपृष्टानां सुहृधाम्ना सुहृत्पुरे विप्रशाप विमूढानां निघ्नतां मुष्टिभिर्मितः। वारुणीं मदिरां कृत्वा मदोन्मथितचेतसाम् अजानतामिवान्योन्यं चतुपञ्चावशेषिताः। प्रायेणेतद्भगवत ईश्वरस्य विचेष्टितं मिथो निघ्नन्ति भूतानि भावयन्ति च यन्मिथः। जलौकसां जले यद्वन् महान्तो दन्त्यणीयशः दुर्बलान् बलिनो राजन् महान्तो बलिनो मिथः। एवं बलिष्ठैर्यदुभिर्महद्भिरतरान् विभुः यदून् यदूभिरन्योन्यं भूभारान् सञ्जहारः। देशकालार्थयुक्तानि यथापोपशमानि च हरन्ति स्मरतश्चित्तं गोविन्दा विहितानि मे। सूत उवाच एवं चिन्तयतो जिष्णोः कृष्णपादसरोरुहं सौहार्देनातिगाढेन शान्तासीद्विमला मतिः। वासुदेवाङ्घ्रनुध्यान परिबृंहितरन्हसा भक्त्या निमर्थिता शेष कषाय दिशनोऽर्जुनः। गीतं भगवता ज्ञानं यत्तत्सङ्ग्राममूर्धनि कालकर्मतमोरुद्धं पुनरध्यगमद्विभुः। विशोको ब्रह्मसम्पत्त्या सच्छिन्नद्वैतसंशयः लीना प्रकृतिनैर्गुण्या दलिङ्गत्वादसम्भवः। निशम्य भगवन्मार्गं संस्थां यदुकुलस्य च स्वपथाय मतिं चक्रे निर्भृतात्मा युधिष्ठिरः। वृथाप्यनुश्रुत्य धनञ्जयोदितं नाशं यदूनां भगवद्गतिं च ताम्। एकान्तभक्त्या भगवत्यधोक्षजे निवेशितात्मोपरिणामसंसृतेः। यया हरत् भुवो भारं तां तनुं विजहावजः। कण्टकं कण्टकेनेव द्वयं चापि शुतुः समम्। यया मत्स्यादिरूपाणि धत्ते जयाद्यथा नटः। भूभारः क्षपितो येन जहौ तच्च कलेवरम्। यदा मुकुन्दो भगवानिनां महीं जहौ स्वतन्वः श्रवणीयसत्कतः। तदा हरेवा प्रतिबुद्धचेतसाम् अधर्महेतुः कलिरन्ववर्तत। युधिष्ठिरस्तत्परिसर्पणं बुधः पुरे च राष्ट्रे च गृहे तथात्मनि। विभाव्यलोभ नृतजिम्न हिंसना द्यधर्मचक्रं गमनाय पर्यधात्। स्वराट्पौत्रं विनयिनाम् आत्मनः सुसमं गणैः तोयनीव्याः पतिं भूमेर् अभ्यषिञ्चदगजाभये। मथुरायां तथा वज्रं शूरसेनापतिं ततः। प्राजापत्यां निरूप्येष्टि मग्नेन पिबदीश्वरः। विसृज्य तत्र तत्सर्वं दुकूलवलयादिकम्। निर्ममो निरहङ्कारः सच्छिन्नाशेषबन्धनः। वाचं जुहाव मनसि तत्प्राण इतरे च तम्। मृत्यावपानं सोत्सर्गं तं पञ्चत्वे यजो हवीत्। ऋत्वे हुत्वा पञ्चत्वं तच्चैकत्वे जुहोन्मुनिः। सर्वमात्मन्यजुहवीद् ब्रह्मण्यात्मानमव्यये। चिरवासा निराहारो बद्धवाङ्मुक्तमूर्धजः। दर्शयन्नात्मनो रूपं जडोन्मत्तपिशाचवत्। अनपेक्षमाणो विरगाद् अशृण्वन् बधिरो यथा। उदीचीं प्रविवेशाशां गतपूर्वां महात्मभिः। यदि ब्रह्मपरं ध्यायन् नावर्तेत यतो गतः। सर्वे तमनु निर्जग्मुर्भ्रातरः कृतनिश्चयाः। बलिना धर्ममित्रेण दृष्ट्वा पृष्टः प्रजा भुवि। ते साधु कृतसर्वार्था ज्ञात्वात्यन्तिकमात्मनः। मनसा धारयामासुर्वैकुण्ठचरणाम्बुजम्। तद्ध्यानोद्रिक्तया भक्त्या विशुद्धदृशनाः परे। तस्मिन्नारायणपदे एकान्तमतयो गतिम् अवापूर्दूरवापां ते असद्भिर्विषयात्मभिः। विधूतकल्मषास्थाने विरजेनात्मनैव हि। विदुरोऽपि परित्यज्य प्रभासे देहमात्मवान्। कृष्णावेशेन तच्चित्तः पितृभिः स्वक्षयं ययौ। द्रौपदी च तदाज्ञाय पतीनामनपेक्षताम्। वासुदेवे भगवति ह्येकान्तमतिरापतम्। यः श्रद्धयैतद् भगवत्प्रियाणाम् पाण्डोः सुतानामिति सम्प्रयाणम्। शृणोत्यलं स्वस्त्यनं पवित्रम् लब्ध्वा हरौ भक्तिमुपैति सिद्धिम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे पाण्डवसर्गारोहणं नाम 15ोऽध्यायः। श्रीकृष्णार्पणम् अस्तु।